अनेक सृष्टिकर्ता च दशधा सृष्टिकारकः यज्ञाङ्गो यज्ञवाराहो भूधरो भूमिपालकः शेतुर्विधरणो चैत्रो हिरण्याक्षान्तकः सुरः दितिकश्यपकामेक हेतुसृष्टिप्रवर्तकः देवाभयप्रदाता च वैकुण्ठाधिपतिर्महान् सर्वगर्वप्रहारी च शनकाद्यखिलार्थदः सर्वाश्वासनकर्ता च भक्ततुल्याहवप्रदः काललक्षणहेतुश्च सर्वार्थज्ञापकः परः भक्तोन्नतिकरः सर्वप्रकारसुखदायकः नानायुद्धप्रहरणो ब्रह्मशापविमोचकः पुष्टिसर्गप्रणेता च गुणसृष्टिप्रवर्तकः कर्दमेष्टप्रदाता च देवहूत्यखिलार्थदः शुक्लनारायणः सत्यकालधर्मप्रवर्तकः ज्ञानावतारसन्तात्मा कपिलः कालनाशकः त्रिगुणाधिपतिसाङ्ख्य शास्त्रकर्ता विशारदः सर्गदूषणहारे च पुष्टिमोक्षप्रवर्तकः लौकिकानन्ददाता च ब्रह्मानन्दप्रवर्तकः भक्तिसिद्धान्तवक्ता च सद्गुणज्ञानदीपकः आत्मप्रदः पूर्णकामो योगात्मा योगभावितः जीवन्मुक्तिप्रद श्रीमानन्यभक्तिप्रवर्तकः कालसामर्थ्यदाता च कालदोषनिवारकः गर्भोत्तमज्ञानदाता कर्ममार्गनियामकः सर्वमार्गनिराकर्ता भक्तिमार्गे कपोषकः सिद्धिहेतु सर्वहेतु सर्वाश्चर्येककारणं चेतनाचेतनपतिः समुद्रपरिपूजितः साङ्ख्याचार्यस्तुतः सिद्धपूजितः सर्वपूजितः